चरकसंहिता चिकित्सास्थानं पञ्चदशोऽध्यायः। ग्रहणीदोषचिकित्सितम्। अथातो ग्रहणीदोषचिकित्सितं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। आयुर्वर्णो बलं स्वास्थ्यमुत्साहोपचयौ प्रभा ओजस्तेजोऽग्नयः प्राणाश्चोक्ता देहाग्निहेतुकाः। शान्तेऽग्नौ म्रियते युक्ते चिरं जीवत्यनामयः रोगी स्याद् विकृते मूलमग्निस्तस्मान्निरुच्यते। यदन्नं देहधात्वोजो बलवर्णादिपोषकं तत्राग्निर्हेतुराहारान्नह्यपक्वाद् रसादयः। अन्नमादानकर्मा तु प्राणः कोष्ठं प्रकर्षति तद्द्रवैर्भिन्नसङ्घातं स्नेहेन मृदुतां गतम्। समानेनावधूतोऽग्निरुदर्यः पवनोद्वहः काले भुक्तं समं सम्यक् पचत्यायुर्विवृद्धये। एवं रसमलायान्नमाशयस्थमधःस्थितः पचत्यग्निर्यथा स्थाल्यामोदनायाम्बुतण्डुलम्। अन्नस्य भुक्तमात्रस्य षड्रसस्य प्रपाकतः मधुराद्यात् कफोभावात् फेनभूत उदीर्यते। परन्तु पच्यमानस्य विदग्धस्याम्लभावतः आशयाच्च्यवमानस्य पित्तमच्छमुदीर्यते। पक्वाशयन्तु प्राप्तस्य शोष्यमाणस्य वह्निना परिपिण्डितपक्वस्य वायुः स्यात् कटुभावतः। अन्नमिष्टं ह्युपहितमिष्टैर्गन्धादिभिः पृथक् देहे प्रीणाति गन्धादीन् घ्राणादीनीन्द्रियाणि च। भौमाप्याग्नेयवायव्याः पञ्चोष्माणः सनाभसाः पञ्चाहारगुणान् स्वान् स्वान् पार्थिवादीन् पचन्ति हि यथा स्वं स्वं च पुष्णन्ति देहे द्रव्यगुणाः पृथक् पार्थिवाः पार्थिवानेव शेषाः शेषांश्च कृत्स्नशः। सप्तभिर्देहधातारो धातवो द्विविधं पुनः यथा स्वमग्निभिः पाकं यान्ति किट्टप्रसादवत्। रसाद्रक्तं ततो मांसं मांसाद्मेदस्ततोऽस्थि च अस्थ्नो मज्जा ततः शुक्रं शुक्रात् गर्भः प्रसादजः। रसात्स्तन्यं ततो रक्तमसृजः कण्डराः सिराः मांसाद्वसा त्वचः षट्च मेदसः स्नायुसम्भवः। किट्टमन्नस्य विण्मूत्रं रसस्य तु कफोऽसृजः पित्तं मांसस्य खमला मलः स्वेदस्तु मेदसः। स्यात्किट्टं केशलोमास्थ्नो मज्ञः स्नेहोक्षिविट्त्वचां प्रसादकिट्टे धातूनां पाकादेवं विधर्च्छतः। परस्परोपसंस्तब्धा धातुस्नेहपरम्परा। वृषादीनां प्रभावस्तु पुष्णाति बलमाशु हि षड्भिः केचिदहोरात्रैरिच्छन्ति परिवर्तनम्। सन्तत्या भोज्यधातूनां परिवृत्तिस्तु चक्रवत्। इत्युक्तवन्तमाचार्यं शिष्यस्त्विदमचोदयत् रसाद्रक्तं विसदृशात् कथं देहेऽभिजायते। रसस्य च न रागोऽस्ति स कथं याति रक्तताम्। द्रवाद्रक्तात् स्थिरं मांसं कथं तज्जायते नृणाम्। द्रवधातोः स्थिरान् मांसाद् मेधसः सम्भवः कथम्। श्लक्ष्णाभ्यां मांसमेदोभ्यां खरत्वं कथमस्थिषु। खरेष्वस्थिषु मज्जा च केन स्निग्धो मृदुस्तथा। मज्ञश्च परिणामेन यदि शुक्रं प्रवर्तते सर्वदेहगतं शुक्रं प्रवदन्ति मनीषिणः। तथास्थिमध्यमज्ञश्च शुक्रं भवति देहिनाम्। छिद्रन्न दृश्यते स्नायु च तन्निःसरति वा कथम्। एवमुक्तस्तु शिष्येण गुरुः प्राहेदमुत्तरम्। तेजोरसानां सर्वेषां मनुजानां यदुच्यते पित्तोष्मणः स रागेण रसो रक्तत्वमृच्छति। वायवम्बुतेजसा रक्तमूष्मणा चाभिसंयुतं
स्थिरतां प्राप्य मांसं स्यात् स्वोष्मणा पक्वमेव तत्। स्वतेजोऽम्बुगुणस्निग्धोद्रिक्तं मेदोऽभिजायते पृथिव्यग्न्यनिलादीनां सङ्घातः स्वोष्मणा कृतः। खरत्वं प्रकरोत्यस्य जायते स्थिततो नृणां करोति तत्र सौशीर्यमस्नां मध्ये समीरणः। मेधसस्तानि पूर्यन्ते स्नेहो मज्जा ततः स्मृतः तस्मान्मज्ञस्तु यः स्नेहः शुक्रं संजायते ततः। वाय्वाकाशादिभिर्भावैः सौशीर्यं जायते स्थिषु तेन स्रवति तच्छुक्रं नवात् कुम्भादिवोदकम्। स्रोतोभिः स्यन्दते देहात् समन्ताच्छुक्रवाहिभिः हर्षेणोदीरितं वेगात् सङ्कल्पाच्च मनोभवात्। विलीनं घृतवद्व्यायामोष्मणा स्थानविच्युतं बस्तौ संभृत्य निर्याति स्थलान्निम्नादिवोदकम्। व्यानेन रसधातुरिः विक्षेपोचितकर्मणा युगपत् सर्वतोजस्रं देहे विक्षिप्यते सदा। क्षिप्यमाणः खवैगुण्याद्रसः सज्जति यत्र सः करोति विकृतिं तत्र खे वर्षमिव तोयदः। दोषाणामपि चैवं स्यादेकदेशप्रकोपणम् इति भौतिकधात्वन्न पक्तॄणां कर्म भाषितम्। अन्नस्य पक्ता सर्वेषां पक्तॄणामधिपो मतः तन्मूलास्ते हि तद्वृद्धिक्षयवृद्धिक्षयात्मकाः। तस्मात्तं विधिवद्युक्तैरन्नपानेन्धनैर्हितैः पालयेत् प्रयतस्तस्य स्थितौ ह्यायुर्बलस्थितिः। यो हि भुङ्क्ते विधिं त्यक्त्वा ग्रहणीदोषजान् गदान् स लौल्याल्लभते शीघ्रं पक्ष्यन्तेतः परन्तु ते। अभोजनादजीर्णाति भोजनाद्विषमाशनात् असात्म्यगुरुशीताति रूक्षसन्दुष्टभोजनात्। विरेकवमनस्नेहविभ्रमाद्व्याधिकर्षणात् देशकालर्तुवैषम्याद्वेगानाञ्च विधारणात्। दुष्यत्यग्निः सदुष्टोन्नं न तत्पचति लघ्वपि अपच्यमानं शुक्तत्वं यात्यन्नं विषरूपताम्। तस्य लिङ्गमजीर्णस्य विष्टम्भः सदनं तथा शिरसोरुक्चमूर्च्छा च भ्रमः पृष्ठकटिग्रहः। जृम्भाङ्गमर्दस्तृष्णा च ज्वरश्छर्दिः प्रवाहणम् अरोचको विपाकश्च घोरमन्नविषं च तत्। संसृज्यमानं पित्तेन दाहं तृष्णां मुखामयान् जनयत्यम्लपित्तं च पित्तजांश्चापरान् गदान्। यक्ष्मपीनसमेहादीन् कफजान् कफसङ्गतं करोति वातसंसृष्टं वातजांश्च गदान् बहून्। मूत्ररोगांश्च मूत्रस्थं कुक्षिरोगान् शकृद्गतं रसादिभिश्च संसृष्टं कुर्याद्रोगान् रसादिजान्। विषमो धातुवैषम्यं करोति विषमं पचन् तीक्ष्णो मन्देन्धनो धातून् विशोषयति पावकः। युक्तं भुक्तवतो युक्तो धातुसाम्यं समं पचन् दुर्बलो विदहत्यन्नं तद्यात्यूर्ध्वमधोऽपि वा। अधस्तु पक्वमामं वा प्रवृत्तं ग्रहणीगदः उच्यते सर्वमेवान्नं प्रायो ह्यस्य विदह्यते। अतिसृष्टं विबद्धं वा द्रवं तदुपदिश्यते तृष्णारोचकवैरस्य प्रसेकतमकान्वितः। शूनपादकरः सास्थिपर्वरुक्षर्दनं ज्वरः लोहामगन्धिस्तिक्ताम्ल उद्गारश्चास्य जायते। पूर्वरूपं तु तस्येदं तृष्णालस्यं बलक्षयः विदाहोन्नस्य पाकश्च चिरात् कायस्य गौरवम्। अग्न्यधिष्ठानमन्नस्य ग्रहणात् ग्रहणीमता नाभेरुपर्ह्यग्निबलेनोपष्टब्धोपबृंहिता। अपक्वं धारयत्यन्नं पक्वं सृजति पार्श्वतः
दुर्बलाग्निबला दुष्टा त्वाममेव विमुञ्चति। वातात् पित्तात् कफाच्च स्यात् तद्रोगस्त्रिभ्य एव च। हेतुल्लिङ्गं रूपभेदान् शृणु तस्य पृथक् पृथक्। कटुतिक्तकषायाति रूक्षशीतलभोजनैः प्रमितानशनात्यध्ववेगनिग्रहमैथुनैः। करोति कुपितो मन्दमग्निं संच्छाद्य मारुतः। तस्यान्नं पच्यते दुःखं शुक्तपाकं खराङ्गता। कण्ठास्य शोषः क्षुत्तृष्णा तिमिरं कर्णयोः स्वनः। पार्श्वोरुवङ्क्षणग्रीवा रुजो भीक्ष्णं विसूचिका। हृत्पीडा कार्श्यदौर्बल्यं वैरस्यं परिकर्तिका। वृद्धिः सर्वरसानां च मनसः सदनं तथा। जीर्णे जीर्यति चात्मानं भुक्ते स्वास्थ्यमुपैति च। स वातगुल्महृद्रोगप्लीहाशङ्की च मानवः। चिराद्दुःखं द्रवं शुष्कं तन्वामं शब्दफेनवत्। पुनः पुनः सृजेद्वर्चः कासश्वासार्दितो नीलात्। कट्वजीर्णविदाह्यम्लक्षाराद्यैः पित्तमुल्बणम्। अग्निमाप्लावयद्धन्ति जलन्तप्तमिवानलम्। सोजीर्णं नीलपीताभं पीताभः सार्यते द्रवम्। पूत्यम्लोद्गारहृत्कण्ठदाहारुचितृडर्दितः। गुर्वति स्निग्धशीतादिभोजनादतिभोजनात्। भुक्तमात्रस्य च स्वप्नाद्धन्त्यग्निं कुपितः कफः। तस्यान्नं पच्यते दुःखं हृल्लासच्छर्द्यरोचकाः। आस्योपदेहमाधुर्यकासष्ठीवनपीनसाः। हृदयं मन्यतेस्त्यानमुदरं स्तिमितं गुरु। दुष्टो मधुर उद्गारः सदनं स्त्रीष्वहर्षणम्। भिन्नामश्लेष्मसंसृष्टगुरुवर्चः प्रवर्तनम्। अकृशस्यापि दौर्बल्यमालस्यं च कफात्मके। यश्चाग्निः पूर्वमुद्दिष्टो रोगानीके चतुर्विधः। तं चापि ग्रहणीदोषं समवर्जं प्रचक्ष्महे। पृथग्वातादिनिर्दिष्टहेतुलिङ्गसमागमे। त्रिदोषं निर्दिशेत्तेषां भेषजं शृण्वतः परम्। ग्रहणीमाश्रितं दोषं विदग्धाहारमूर्छितं। सविष्टम्भप्रसेकार्तिविदाहारुचिगौरवैः। आमलिङ्गान्वितं दृष्ट्वा सुखोष्णेनाम्बुनोद्धरेत्। फलानां वा कषायेण पिप्पलीसर्षपैस्तथा। लीनं पक्वाशयस्थं वाप्यामं श्राव्यं सदीपनैः। शरीरानुगते सामे रसे लङ्घनपाचनम्। विशुद्धामाशयायास्मै पञ्चकोलादिभिः श्रुतं। दद्यात्पेयादिलघ्वन्नं पुनर्योगांश्च दीपनान्। ज्ञात्वा तु परिपक्वामं मारुतग्रहणीगदम्। दीपनीययुतं सर्पिः पाययेताल्पशोभिषक्। किञ्चित्सन्धुक्षिते त्वग्नौ सक्तविण्मूत्रमारुतं। द्व्यहं त्र्यहं वा संस्नेह्य स्विन्नाभ्यक्तन्निरूहयेत्। तत एरण्डतैलेन सर्पिषा तैल्वकेन वा। सक्षारेणानिले शान्ते स्रस्तदोषं विरेचयेत्। शुद्धं रूक्षाशयं बद्धवर्चसं चानुवासयेत्। दीपनीयाम्लवातघ्नसिद्धतैलेन मात्रया। निरूढं च विरिक्तं च सम्यक् चैवानुवासितं। लघ्वन्नं प्रतिसम्भुक्तं सर्पिरभ्यासयेत् पुनः। द्वे पञ्चमूले सरलं देवदारुसनागरं। पिप्पलीं पिप्पलीमूलं चित्रकं हस्तिपिप्पलीं। शणबीजं यवान्कोलान् कुलत्थान् सुषवीन् तथा। पाचयेदारनालेन दध्ना सौवीरकेण वा। चतुर्भागावशेषेण पचेत्तेन घृताढकं। स्वर्जिकायावशुकाख्यौ क्षारौ दत्त्वा च युक्तितः।
सैन्धवौद्भिदसामुद्रबिडानां रोमकस्य च ससौवर्चलपाक्यानां भागान् द्विपलिकान् पृथक् विनीय चूर्णितान् तस्मात् पाययेत् प्रसृतं बुधः करोत्यग्निं बलं वर्णं वातघ्नं भुक्तपाचनम् इति दशमूलाद्यं घृतम्। त्र्यूषणत्रिफलाकल्के बिल्वमात्रे गुडात्पले सर्पिषोष्टपलं पक्त्वा मात्रां मन्दानलः पिबेत् इति त्र्यूषणाद्यं घृतम्। पञ्चमूलाभयाव्योष पिप्पलीमूलसैन्धवैः रास्नाक्षारद्वयाजाजी विडङ्गषटिभिर्घृतम्। शुक्तेन मातुलुङ्गस्य स्वरसेनार्द्रकस्य च शुष्कमूलककोलाम्बुचुक्रिकादाडिमस्य च तक्रमस्तु सुरामण्डसौवीरकतुषोदकैः काञ्जिकेन च तत्पक्वमग्निदीप्तिकरं परम्। शूलगुल्मोदरश्वासकासानिलकफापहं सबीजपूरकरसं सिद्धं वा पाययेद्घृतम्। सिद्धमभ्यञ्जनार्थं च तैलमेतैः प्रयोजयेत् एतेषामौषधानां वा पिबेच्चूर्णं सुखाम्बुना। वाते श्लेष्मावृते सामे कफे वा वायुनोद्धते दद्याच्चूर्णं पाचनार्थमग्निसन्दीपनं परम् इति पञ्चमूलाद्यं घृतं चूर्णं च। मज्जत्यामा गुरुत्वाद्विट्पक्वातुप्लवते जले विनातिद्रवसङ्घात शैत्यश्लेष्मप्रदूषणात् परीक्षैवं पुरासामं निरामयि चामदोषिणं विधिनोपाचरेत् सम्यक् पाचनेनेतरेण वा। चित्रकं पिप्पलीमूलं द्वौक्षारौ लवणानि च व्योषं हिङ्गवजमोदानि च चव्यं चैकत्र चूर्णयेत्। गुटिका मातुलुङ्गस्य दाडिमस्य रसेन वा कृता विपाचयत्यामन्दीपयत्याशु चानलम् इति चित्रकाद्या गुटिका। नागरातिविषामुस्तक्वाथः स्यादामपाचनः मुस्तान्तकल्कः पथ्या वा नागरैः चोष्णवारिणा। देवदारुवचामुस्तनागरातिविषाभयाः वारुण्यामासुतास्तो ये कोष्णे वा लवणाः पिबेत्। वर्चस्यामे सशूले च पिबेद्वा दाडिमाम्बुना विडेन लवणं पिष्टं बिल्वै चित्रकनागरम्। सामे वा सकफे वाते कोष्ठशूलकरे पिबेत् कलिङ्गहिङ्वतिविषावचा सौवर्चलाभयाः। छर्द्यर्षो ग्रन्थिशूलेषु पिबेदुष्णेन वारिणा पथ्या सौवर्चलाजाजी चूर्णं मरिचसंयुतम्। अभयां पिप्पलीमूलं वचां कटुकरोहिणीं पाठां वत्सकबीजानि चित्रकं विश्वभेषजम्। पिबेन्निष्क्वाथ्यचूर्णं वा कृत्वा कोष्णेन वारिणा पित्तश्लेष्माभिभूतायां ग्रहण्यां शूलनुद्धितम्। सामे सातिविषं व्योषं लवणक्षारहिङ्गु च निःक्वाथ्यपाययेच्चूर्णं कृत्वा वा कोष्णवारिणा। पिप्पलीन्नागरं पाठां सारिवां बृहतीद्वयं चित्रकं कौटजं बीजं लवणान्यथ पञ्च च तच्चूर्णं सयवक्षारं दध्युष्णाम्बुसुरादिभिः पिबेदग्निविवृद्ध्यर्थं कोष्ठवातहरन् नरः। मरिचाङ्कुञ्चिकाम्बष्ठा वृक्षाम्लाः कुडवाः पृथक् फलानि दश चाम्लस्य वेतसस्य फलार्धिकम्। सौवर्चलं बिडम्पाक्यं यवक्षारः ससैन्धवः षटीपुष्करमूलानि हिङ्गुशिवाटिका। तत्सर्वमेकतः सूक्ष्मं चूर्णं कृत्वा प्रयोजयेत् हितं वाताभिभूतायां ग्रहण्यामरुचौ तथा इति मरिचाद्यै चूर्णम्। चतुर्णां प्रस्थमम्लानां त्र्यूषणस्य फलत्रयं
लवणानाय च चत्वारि शर्करायाः पलाष्टकम् संचूर्ण्य शाकसूपान्न रागादिष्ववचारयेत् कासाजीर्णा रुचिश्वास हृत्पाण्ड्वामयशूलनुत् चव्यत्वक् पिप्पलीमूल धातकी व्योषचित्रकान् कपित्थं बिल्वमम्बष्ठां शाल्मलं हस्तिपिप्पलीम् शिलोद्भेदं तथा जाजीं पिष्ट्वा बदरसंमितं परिभर्ज्य घृते दध्ना यवागुं साधयेद्भिषक् रसैः कपित्थचुक्रीका वृक्षाम्लैर्दाडिमस्य च सर्वातिसारग्रहणी गुल्मार्षः प्लीहनाशिनी पैञ्चकोलकयूषश्च मूलकानां च शोषणः स्निग्धो दाडिमतक्राम्लो जाङ्गलः संस्कृतो रसः क्रव्याधस्वरसः शस्तो भोजनार्थे सदीपनः तक्रारनालमद्यानि पानीयारिष्ट एव च तक्रन्तु ग्रहणीदोषे दीपनग्राहिलाघवात् श्रेष्ठं मधुरपाकित्वान्न च पित्तं प्रकोपयेत् कषायोष्णविकाशित्वाद्रौक्ष्याच्चैव कफे हितम् वाते स्वाद्वम्लसान्द्रत्वात् सद्यस्कमविदाहितत् तस्मात्तक्रप्रयोगाये जठराणां तथार्शसाम् विहिता ग्रहणीदोषे सर्वशस्तान् प्रयोजयेत् यवान्यामलके पथ्या मरिचं त्रिपलांशिकम् लवणानि पलांशानि पैञ्चचैकत्र चूर्णयेत् तक्रे तदासुतै जातं तक्रारिष्टं पिबेन्नरः दीपनं शोथगुल्मार्षः कृमिमेदोदरापहम् इति तक्रारिष्टः स्वस्थानगतमुत्क्लिष्टम् अग्निनिर्वापकं भिषक् पित्तं ज्ञात्वा विरेकेण निर्हरेद्वमनेन वा अविदाहिभिरन्नैश्च लघुभिस्तिक्तसंयुतैः जाङ्गलानां रसैर्यूषैर्मुद्गादीनां खडैरपि दाडिमाम्लैः ससर्पिष्कैर्दीपनग्राहिसंयुतैः तस्याग्निं दीपयेच्चूर्णैः सर्पिर्भिश्चापि तिक्तकैः चन्दनं पद्मकोशीरं पाठां मूर्वाङ्कुटन्नटं षड्ग्रन्था सारिवा स्फोता सप्तपर्णाटरूषकान् पटोलोदुम्बराश्वत्थवटप्लक्षकपीतनान् कटुकां रोहिणीं मुस्तन्निम्बै च द्विपलांशिकम् द्रोणेपां साधयेत्पादशेषे प्रस्थं घृतात्पचेत् किराततिक्तेन्द्रयववीरामागधिकोत्पलैः कल्कैरक्षसमैः पेयं तत्पित्तग्रहणी गदे तिक्तकं यद्घृतैः चोक्तं कौष्ठिके तच्च दापयेत् इति चन्दनाद्यं घृतम् नागरातिविषे मुस्तन्धातकी च रसायजनं वत्सकत्वक्फलं बिल्वं पाठां कटुकरोहिणीम् पिबेत्समांशं तच्चूर्णं सक्षौद्रं तण्डुलाम्बुना पैत्तिके ग्रहणीदोषे रक्तं यच्चोपवेश्यते अर्षांसि च गुदे शूलैः जयेच्चैव प्रवाहिकां नागराद्यमिदै चूर्णं कृष्णात्रेयेण पूजितम् इति नागराद्यै चूर्णम् भूनिम्बकटुकाव्योष मुस्तकेन्द्रयवान् समान् द्वौ चित्रकाद्वत्सकत्वग्भागान् षोडश चूर्णयेत् गुडशीताम्बुना पीतं ग्रहणीदोषगुल्मनुत् कामलाज्वरपाण्डुत्वमेहारुच्यतिसारनुत् इति भूनिम्बाद्यै चूर्णम् वचामतिविषां पाठां सप्तपर्णं रसायजनं स्योनाकोदीच्च कट्वङ्गवत्सकत्वग्दुरालभाः दार्वीं पर्पटकं पाठां यवानीं मधुशिग्रुकं पटोलपत्रं सिद्धार्थान् यूथिकाय जातिपल्लवान् जम्वाम्रबिल्वमध्यानि निम्बशाकफलानि च
तद्रोगशममन्विच्छन् भूनिम्बाद्येन योजयेत्। किराततिक्तः षड्ग्रन्था त्रायमाणा कटुत्रिकं चन्दनं पद्मकोशीरं दार्वी त्वक्कटुरोहिणी। कुटजत्वक्फलं मुस्तं यवानी देवदारु च पटोलनिम्बपत्रैला सौराष्ट्रतिविषात्वचः। मधुशिग्रोश्च बीजानि मूर्वापर्पटकस्तथा तच्चूर्णं मधुना लेह्यं पेयं मद्यैर्जलेन वा। हृत्पाण्डुग्रहणीरोगगुल्मशूलारुचिज्वरान् कामलां सन्निपातञ्च मुखरोगांश्च नाशयेत् इति किराताद्यं चूर्णम्। ग्रहण्यां श्लेष्मदुष्टायां वमितस्य यथाविधि कट्वम्ललवणक्षारैस्तिक्तैश्चाग्निं विवर्धयेत्। पलाशैश्चित्रकैः चव्यं मातुलुङ्गं हरितकीं पिप्पलीं पिप्पलीमूलं पाठान्नागरधान्यकम्। कार्षिकाण्युदकप्रस्थे पक्त्वा पादावशेषितं पानीयार्थं प्रयुञ्जीत यवागून् तैश्च साधयेत्। शुष्कमूलकयूषेण कौलत्थेनाथवा पुनः कट्वम्लक्षारपटुना लघून्यन्नानि भोजयेत्। अम्लै चानुपिबेत्तक्रन्तक्रारिष्टमथापि वा मदिरां मध्वरिष्टं वा निगदं सीधुमेव वा। द्रोणं मधुकपुष्पाणां विडङ्गानां ततोर्धतः चित्रकस्य ततोर्धं स्यात् तथा भल्लातकाढकम्। मैजिष्ठाष्टफलै चैव त्रिद्रोणेपां विपाचयेत् द्रोणशेषं तु तच्छीतं मध्वर्धाढकसंयुतम्। एलामृणाला गुरुभिश्चन्दनेन च रूषिते कुम्भे मासस्थितं जातमासवन्तं प्रयोजयेत्। ग्रहणीं दीपयत्येव बृंहणः कफपित्तजित् शोथं कुष्ठं किलासं च प्रमेहांश्च प्रणाशयेत् इति मधुकासवः। मधुकपुष्पस्वरसं श्रुतमर्धक्षयीकृतं क्षौद्रपादयुतं शीतं पूर्ववत् सन्निधापयेत्। तं पिबन् ग्रहणीदोषान् जयेत् सर्वान् हिताशनः तद्वद् द्राक्षेक्षु खर्जूरस्वरसानासुतान् पिबेत्। प्रस्थौ दुरालभाया द्वौ प्रस्थमामलकस्य च दन्तीचित्रकमुष्टी द्वे प्रत्यग्रै चाभया शतम्। चतुर्द्रोणेऽम्भसः पक्त्वा शीतं द्रोणावशेषितं सगुडद्विशतं पूतं मधुनः कुडवायुतम्। तद्वत्प्रियङ्गोः पिप्पल्या विडङ्गानां च चूर्णितैः कुडवैर्घृतकुम्भस्थं पक्षाज्जातं ततः पिबेत्। ग्रहणीपाण्डुरोगार्षः कुष्ठविसर्पमेहनुत् स्वरवर्णकरश्चैष रक्तपित्तकफापहः इति दुरालभासवः। हरिद्रापञ्चमूले द्वे वीरर्षभकजीवकम् येषां पञ्चफलान् भागांश्चतुर्द्रोणेऽम्भसः पचेत्। द्रोणशेषे रसे पूते गुडस्य द्विशतंभिषक् चूर्णितान् कुडवार्धांशान् प्रक्षिपेच्च समाक्षिकान्। प्रियङ्गुमुस्तमैजिष्ठा विडङ्गमधुकप्लवान् लोध्रं शाबरकं चैव मासार्धस्थं पिबेत्तु तम्। एष मूलासवः सिद्धो दीपनो रक्तपित्तजित् आनाह कफहृद्रोग पाण्डुरोगाङ्गसादनुत् इति मूलासवः। प्रास्तिकं पिप्पलीं पिष्ट्वा गुडं मध्यं बिभीतकात् उदकप्रस्थसंयुक्तं यवपल्ले निधापयेत्। तस्मात्फलं सुजातात्तु सलिलाञ्जलिसंयुतं पिबेत्पिण्डासवो ह्येष रोगानीकविनाशनः। स्वस्थोऽप्येनं पिबेन्मासन्नरस्निग्धरसाशनः इच्छन्स्तेषामनुत्पत्तिं रोगाणां येऽत्र कीर्तिताः इति पिण्डासवः। नवे पिप्पलिमध्वाक्ते कलसे गुरुधूपिते
मध्वाढकं जलसमं चूर्णानीमानि दापयेत्। कुडवार्धं विडङ्गानां पिप्पल्याः कुडवन्तथा चतुर्थिकांशां त्वक्क्षीरीं केशरं मरिचानि च त्वगेलापत्रकशटीक्रमुकातिविशाघनान् हरेण्वेल्वालुतेजोह्वा पिप्पलीमूलचित्रकान् कार्षिकांस्तत्स्थितं मासमत ऊर्ध्वं प्रयोजयेत् मन्दं सन्दीपयत्यग्निं करोति विषमं समम् हृत्पाण्डुग्रहणीरोगकुष्ठार्शः श्वयथुज्वरान् वातश्लेष्मामयांश्चान्यान् मध्वरिष्टो व्यपोहति इति मध्वरिष्टः। समूलां पिप्पलीं क्षारौ द्वौ पञ्चलवणानि च मातुलुङ्गाभयारास्ना शटी मरिचनागरं कृत्वा समांशं तच्चूर्णं पिबेत् प्रातः सुखाम्बुना श्लेष्मिके ग्रहणीदोषे बलवर्णाग्निवर्धनम् एतैरेवौषधैः सिद्धं सर्पिः पेयं समारुते गौल्मिके षट्फलं प्रोक्तं भल्लातकघृतं च यत् बिडङ्कालोत्थलवणं सर्जिकायवशूकजं सप्तलाङ्कण्टकारी च चित्रकै चेति दाहयेत् सप्तकृत्वः श्रुतस्यास्य क्षारस्य द्व्याढकेन तु आढकं सर्पिषः पक्त्वा पिबेदग्निविवर्धनम् इति क्षारघृतम्। समूलां पिप्पलीं पाठां चव्येन्द्रयवनागरं चित्रकातिविषे हिङ्गु स्वदंष्ट्रां कटुरोहिणीं वचाञ्च कार्षिकं पञ्च लवणानां फलानि च दध्नः प्रस्थद्वये तैलसर्पिषोः कुडवद्वये खण्डीकृतानि निष्कात्य शनैरन्तर्गते रसे अन्तर्धूमं ततो दग्ध्वा चूर्णं कृत्वा घृताप्लुतम् पिबेत्पाणितलं तस्मै जीर्णे स्यान्मधुराशनः वातश्लेष्मामयान् सर्वान् हन्याद्विषगरांश्च सः भल्लातकं त्रिकटुकं त्रिफलाल्लवणत्रयम् अन्तर्धूमं द्विपलिकं गोपुरीशाग्निना दहेत् स क्षारः सर्पिषा पीतो भोज्येवाप्यवचूर्णितः हृत्पाण्डुग्रहणीदोष गुल्मोदावर्तशूलनुत् दुरालभाङ्करञ्जौ द्वौ सप्तपर्णं सवत्सकं षड्ग्रन्थां मदनं मूर्वां पाठामारग्वधन् तथा गोमूत्रेण समांशानि कृत्वा चूर्णानि दाहयेत् दग्ध्वा च तं पिबेत् क्षारं ग्रहणीबलवर्धनम् भूनिम्बं रोहिणीं तिक्तां पटोलन्निम्बपर्पटं दहेन्माहिषमूत्रेण क्षार एषोऽग्निवर्धनः द्वे हरिद्रे वचाकुष्ठं चित्रकः कटुरोहिणी मुस्तैं च वस्तमूत्रेण दहेत् क्षारोऽग्निवर्धनः चतुष्फलं सुधाकाण्डात् त्रिफलं लवणत्रयात् वार्ताकी कुडवै चार्कादष्टौ द्वे चित्रकात्फले दग्धानि वार्ताकुरसे गुटिका भोजनोत्तराः भुक्तं भुक्तं पचन्त्याशु कासश्वासार्शसां हिताः विसूचिका प्रतिश्याय हृद्रोगशमनाश्च ताः इत्येषा क्षारगुटिका कृष्णात्रेयेण कीर्तिता इति क्षारगुडिका वत्सकातिविषे पाठान् दुःस्पर्शां हिङ्गुचित्रकं चूर्णीकृत्य पलाशाग्रक्षारे मूत्रस्रुते पचेत् आयसे भाजने सान्द्रात् तस्मात् कोलं सुखाम्बुना मद्यैर्वा ग्रहणीदोष शोथार्षः पाण्डुमान् पिबेत् इति चतुर्थक्षारः त्रिफलाङ्कटभिं चव्यं बिल्वमध्यमयोरजः रोहिणीं कटुकां मुस्तं कुष्ठं पाठां च हिङ्गु च मधुकं मुष्ककयवक्षारौ त्रिकटुकं वचां विडङ्गं पिप्पलीमूलं स्वर्जिकान्निम्बचित्रकौ मूर्वाजमोदेन्द्रयवान् गुडूचीन् देवदारु च कार्षिकं लवणानां च पञ्चानां पलिकान् पृथक् भागान् दध्नि त्रिकुडवे
घृततैलेन मूर्छितम् अन्तर्धूमं शनैर्दग्ध्वा तस्मात् पाणितलं पिबेत्। सर्पिषा कफवातार्षो ग्रहणी पाण्डुरोगवान् प्लीहमूत्रग्रहश्वास हिक्काकासक्रिमिज्वरान्। शोषातिसारौ श्वयथुं प्रमेहानाहहृद्ग्रहान् हन्यात् सर्वविषयी चैव क्षारोऽग्निजननो वरः। जीर्णे रसैर्वा मधुरैरश्नीयात् पयसापि वा इति पञ्चमक्षारः। त्रिदोषे विधिवद्वैद्यः पञ्चकर्माणि कारयेत्। घृतक्षारासवारिष्टान् दद्याच्चाग्निविवर्धनान्। क्रियाया चानिलादीनां निर्दिष्टाग्रहणीं प्रति व्यत्यासात्तां समस्तां वा कुर्याद्दोषविशेषवित्। स्नेहनं स्वेदनं शुद्धिर्लङ्घनं दीपनै च यत् चूर्णानि लवणक्षारमध्वरिष्टसुरासवाः। विविधास्तक्रयोगाश्च दीपनानां च सर्पिषां ग्रहणीरोगिभिः सेव्याः क्रियां चावस्थिकीं शृणु। ष्ठीवनं श्लैष्मिके रूक्षं दीपनं तिक्तसंयुतं सकृद्रूक्षं सकृत्स्निग्धं कृशे बहुकफे हितम्। परीक्ष्यामं शरीरस्य दीपनं स्नेहसंयुतं दीपनं बहुपित्तस्य तिक्तं मधुरसंयुतं। बहुवातस्य तु स्नेहलवणाम्लयुतं हितं सन्धुक्षति तथा वह्निरेषां विधिवदिन्धनैः। स्नेहमेव परं विद्यात् दुर्बलानलदीपनं नालं स्नेहसमिद्धस्य क्षमायान्नं सुगुर्वपि। मन्दाग्निरविपक्वं तु पुरीशं योतिसार्यते दीपनीयौषधैर्युक्तां घृतमात्रां पिबेत्तु सः। तया समानः पवनः प्रसन्नो मार्गमास्थितः अग्नेः समीपचारित्वादाशु प्रकुरुते बलं। काठिन्याद्यः पुरीशन्तु कृच्छ्रान् मुञ्चति मानवः। सघृतं लवणैर्युक्तं नरोन्नावग्रहं पिबेत्। रौक्षान्मन्दे पिबेत् सर्पिस्तैलं वा दीपनैर्युतम्। अतिस्नेहात्तु मन्देऽग्नौ चूर्णारिष्टासवाहिताः भिन्ने गुदोपलेपात्तु मले तैलसुरासवाः। उदावर्तात्तु मन्देऽग्नौ निरुहाः स्नेहबस्तयः दोषवृद्ध्या तु मन्देऽग्नौ शुद्धो दोषविधिं चरेत्। व्याधियुक्तस्य मन्दे तु सर्पिरेवाग्निदीपनम् उपवासाच्च मन्देऽग्नौ यवागूभिः पिबेद्घृतम्। अन्नावपीडितं बल्यं दीपनं ब्रूहणै च तत् दीर्घकालप्रसङ्गात्तु क्षामक्षीणकृशान्नरान्। प्रसहानां रसैः साम्लैर्भोजयेत् पिशिताशिनां लघु तीक्ष्णोष्णशोधित्वाद्दीपयन्त्याशु ते नलम्। मांसोपचितमांसत्वात् तथाशुतरबृंहणाः नाभोजनेन कायाग्निर्दीप्यते नातिभोजनात्। यथा निरिन्धनो वह्निरल्पो वातीन्धनावृतः स्नेहान्नविधिभिश्चित्रैश्चूर्णारिष्टसुरासवैः। सम्यक् प्रयुक्तैर्भिषजा बलमग्नेः प्रवर्धते यथा हि सारदार्वग्निः स्थिरः सन्तिष्ठते चिरम्। स्नेहान्नविधिभिस्तद्वदन्तरग्निर्भवेत् स्थिरः हितै जीर्णे मितै चाश्नश्चिरमारोग्यमश्नुते। अवैषम्येण धातूनामग्निवृद्धौ यतेतना समैर्दोषैः समो मध्ये देहस्योष्माग्निसंस्थितः। पचत्यन्नं तदारोग्यपुष्ट्यायुर्बलवृद्धये दोषैर्मन्दोऽतिवृद्धो वा विषमैर्जनयेद्गदान्। वाच्यं मन्दस्य तत्रोक्तमतिवृद्धस्य वक्ष्यते नरे क्षीणकफे पित्तं कुपितं मारुतानुगम्। स्वोष्मणा पावकस्थाने बलमग्नेः प्रयच्छति
तदा लब्धबलो देहे विरूक्षे सानिलो नलः। परिभूय पचत्यन्नं तैक्ष्ण्यादाशु मुहुर्मुहुः। पक्त्वान्नं स ततो धातूञ्छोणितादीन् पचत्यपि। ततो दौर्बल्यमातङ्कान् मृत्युञ्चोपनयेन्नरम्। भुक्तेन्ने लभते शान्तिं जीर्णमात्रे प्रताम्यति। तृट्श्वासदाहमूर्च्छाद्या व्याधयोऽत्यग्निसम्भवाः। तमत्यग्निं गुरुस्निग्धशीतैर्मधुरविज्जलैः। अन्नपानैर्नयेच्छान्तिं दीप्तमग्निमिवाम्बुभिः। मुहुर्मुहुरजीर्णेऽपि भोज्यान्यस्योपहारयेत्। निरिन्धनोऽन्तरं लब्ध्वा यथैनं न विपादयेत्। पायसं कृशरां स्निग्धं पैष्टिकं गुडवैकृतम्। अद्यात्तथौदकानूपपिशितानि भृतानि च मत्स्यान् विशेषतः श्लक्ष्णान् स्थिरतोयचरांस्तथा। आविकञ्च भृतं मांसमद्यादत्यग्निनाशनम्। यवागुं समधूच्छिष्टां घृतं वा क्षुधितः पिबेत्। गोधूमचूर्णमन्थं वा व्यधयित्वा शिरां पिबेत्। पयो वा शर्करा सर्पिर्जीवनीयौषधैः श्रुतम्। फलानां तैलयोनीनामुत्कृञ्चाश्च सशर्कराः। मार्दवै जनयन्त्यग्नेः स्निग्धा मांसरसास्तथा। पिबेच्छीताम्बुना सर्पिर्मधूच्छिष्टेन संयुतम्। गोधूमचूर्णं पयसा ससर्पिष्कं पिबेन्नरः। आनूपरससिद्धान् वा त्रीन् स्नेहांस्तैलवर्जितान्। पयसा संमितै चापि घनं त्रिस्नेहसंयुतम्। नारीस्तन्येन संयुक्तां पिबेदौदुम्बरीं त्वचं। ताभ्यां वा पायसं सिद्धमद्यादत्यग्निशान्तये। श्यामा त्रिवृद्विपक्वं वा पयोदद्याद्विरेचनम्। असकृत्पित्तशान्त्यर्थं पायसप्रतिभोजनम्। प्रसमीक्षभिषक्प्राज्ञस्तस्मै दद्याद्विधानवित्। यत्किञ्चिन्मधुरं मेद्यं श्लेष्मलं गुरुभोजनम्। सर्वं तदत्यग्निहितं भुक्त्वा प्रस्वपनं दिवा। मेद्यान्यन्नानि योऽत्यग्नावप्रतान्तः समश्नुते। न तन्निमित्तं व्यसनं लभते पुष्टिमेव च। कफे वृद्धे जिते पित्ते मारुते चानलः समः। समधातोः पचत्यन्नं पुष्ट्यायुर्बलवृद्धये। भवन्ति चात्र पथ्यापथ्यमिहैकत्र भुक्तं समशनं मतम्। विषमं बहुवाल्पं वाप्यप्राप्तातीतकालयोः। भुक्तं पूर्वान्नशेषे तु पुनरध्यशनं मतम्। त्रीण्यप्येतानि मृत्युं वा घोरान् व्याधीन् सृजन्ति वा। प्रातराशे त्वजीर्णेऽपि सायमाशो न दुष्यति। दिवा प्रबुध्यतेऽर्केण हृदयं पुण्डरीकवत्। तस्मिन् विबुद्धे स्रोतांसि स्फुटत्वं यान्ति सर्वशः। व्यायामाच्च विहाराच्च विक्षिप्तत्वाच्च चेतसः। न क्लेदमुपगच्छन्ति दिवा तेनास्य धातवः। अक्लिन्नेष्वन्नमासिक्तमन्यत्तेषु न दुष्यति। अविदग्ध इव क्षीरे क्षीरमन्यद्विमिश्रितम्। नैव दूष्यति तेनैव समं सम्पद्यते यथा। रात्रौ तु हृदये म्लाने संवृतेष्वयनेषु च। यान्ति कोष्ठे परिक्लेदं संवृते देहधातवः। क्लिन्नेष्वन्यदपक्वेषु तेष्वासिक्तं प्रदुष्यति। विदग्धेषु पयःस्वन्यत् पयस्तप्तमिवार्पितम्। नैषेष्वाहारजातेषु नाविपक्वेषु बुद्धिमान्। तस्मादन्यत् समश्नीयात् पालयिष्यन् बलायुषी। तत्र श्लोकाः अन्तरग्निगुणा देहं यथा धारयते च सः। यथान्नं पच्यते यांश्च यथाहारः करोत्यपि। ये ज्ञयो यांश्च पुष्यन्ति यावन्तो ये पचन्ति यान्। रसादीनां क्रमोत्पत्तिर्मलानां तेभ्य एव च। वृष्याणाम् आशुकृद्धेतुर्धातुकालोद्भवक्रमः।
रोगैकदेशकृद्धेतुरन्तरग्निर्यथाधिकः प्रदुष्यति यथा दुष्टो यान् रोगान् जनयत्यपि ग्रहणीया यथा यच्च ग्रहणीदोषलक्षणम् पूर्वरूपं पृथक् चैव व्यञ्जनं सचिकित्सितं चतुर्विधस्य निर्दिष्टं तथा चावस्थिकी क्रिया जायते च यथात्यग्निर्यच्च तस्य चिकित्सितम् उक्तवानिह तत्सर्वं ग्रहणीदोषके मुनिः इति अग्निवेशकृते तन्त्रे अप्राप्ते दृढबलसम्पूरिते चिकित्सास्थाने ग्रहणीचिकित्सितं नाम 15 अध्यायः।